अस्तु महोदय। हरि ओम नमः हरि सर्वेभ्यः येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। पूर्वस्मिन् वर्गे अस्माभिः दशगणानां विषये विशेषरूपेण नियमाः दृष्टाः। अस्तु तर्हि पूर्वस्मिन् वर्गे अस्माभिः दशगणानां विषये अध्ययनं कृतम्। अद्य दशलकाराणां विषये विस्तारेण पश्यामः। तत्पूर्वं या पाठिका अस्माभिः या पीठिका अस्माभिः पूर्वं दृष्टा पुनरेकवारं झटिति पश्यामः। संस्कृते वाक्यम् इत्युक्ते पदानां समूहः। पदानि सुबन्तपदानि सन्ति नो चेत् तिङन्तपदानि सन्ति। सुबन्तपदानि इत्युक्ते नामपदानि, तिङन्तपदानि इत्युक्ते क्रियापदानि। सुप् यस्य अन्ते तत् सुबन्तं, तिङ् यस्य अन्ते तत् तिङन्तम्। ये प्रत्ययः प्रातिपदिकेभ्यः आगच्छन्ति ते सुप् प्रत्ययः सन्ति। तेषां समीकरणं कीदृशं लिखामः? प्रातिपदिकं प्लस् सुप् प्रत्ययः इस् इक्वल् टु नामपदम्। यथा राम प्लस् औ इस् इक्वल् टु रामौ। तथैव ये प्रत्ययः धातुभ्यः आगच्छन्ति ते तिङ् प्रत्ययः। तत्र धातु प्लस् तिङ् प्रत्ययः इस् इक्वल् टु क्रियापदम् इति मूलसमीकरणमस्ति। यथा अस् प्लस् ति इस् इक्वल् टु अस्ति। परन्तु ह्यस्तनवर्गे अस्माभिः किं दृष्टम्? धातु प्लस् विकरणप्रत्ययः प्लस् तिङ् प्रत्ययः इस् इक्वल् टु क्रियापदम् इति नूतनसूत्रम् इति नूतनसमीकरणं भवति। लकाराः अपि धातु प्लस् तिङ् प्रत्ययः इस् इक्वल् टु क्रियापदम् अस्य समीकरणस्य विषये एव अधिकं वदन्ति। अतः अद्यापि एतत् समीकरणं स्वीकृत्य एव अग्रे गच्छामः। धातु प्लस् तिङ् प्रत्ययः इस् इक्वल् टु क्रियापदम्। धातूनां विषये अस्माभिः किं किं दृष्टम्? 2000 धातवः सन्ति। तेषां 3 विभागाः कृताः। परस्मैपदिधातवाः, आत्मनेपदीधातवाः नो चेत् उभयपदीधातवाः। तिङ्प्रत्ययानाम् 18 संख्या, प्रत्येकस्य लकारस्य 18 संख्या अस्ति। प्रत्येकस्य लकारस्य प्रत्येकस्य पदस्य 9 तिङ्प्रत्ययाः। कीदृशाः जायन्ते? 3 पुरुषाः, प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः। 3 वचनानि आहत्य 9 परस्मैपदस्य, 9 आत्मनेपदस्य, एतादृशम् 18 प्रत्ययाः प्रत्येकस्य लकारस्य उद्भवन्ति। इदानीं लकाराणां विषये किञ्चित् अधिकम् अध्ययनं कुर्मः। वयं सर्वे जानीमः लकाराः इत्युक्ते सर्वाणि क्रियापदानि यदा वयं प्रयोक्तुम् इच्छामः तर्हि कस्यचन लकारस्य प्रयोगं कृत्वा तेषां रूपसिद्धिः करणीया। लट् लकारः, लृट् लकारः, लोट् लकारः, एते सर्वे भिन्नाः भिन्नाः लकाराः सन्ति। तदपि वयं जानीमः। इदानीं पश्यामः कति लकाराः सन्ति, तेषां नामानि कथं निर्मितानि सन्ति। पश्यन्तु, ल इति अक्षरं स्वीकुर्मश्चेत् ल प्लस् अ प्लस् ट इति लट् इति लट् लकारस्य नाम निर्मितमस्ति। इदानीम् अकारस्य स्थाने यदि इकारं स्थापयामश्चेत् ल प्लस् इ प्लस् ट लिट् लिट् लकार इति नामसिद्धिर्भवति। तत्र उकारं स्थापयामश्चेत् ल प्लस् उ प्लस् ट लुट्। ऋकारं स्थापयामश्चेत् ल प्लस् ऋ प्लस् ट लृट्। एकारं स्थापयामश्चेत् ल प्लस् ए प्लस् ट लेट्। ओकारं स्थापयामश्चेत् ल प्लस् ओ प्लस् ट लोट्। अनेन प्रकारेण लकारटकारयोः मध्ये भिन्नाः भिन्नाः स्वराः आगच्छन्ति चेत् एतेषां सर्वेषां लकाराणां नामानि सिद्ध्यन्ति। तथैव अन्येषां लकाराणां विषये अपि अस्ति। ल प्लस् अ प्लस् ङ इस् इक्वल् टु लङ्।
ल प्लस ई प्लस ng इज इक्वल टू लिंग, ल प्लस ऊ प्लस ng इज इक्वल टू लुंग, ल प्लस ऋ प्लस ng इज इक्वल टू लृंग. ng इत्यनेन अक्षरेण केवलं चत्वारः लकाराः समाप्यन्ते, ट इत्यनेन अक्षरेण अन्ये षट् लकाराः समाप्यन्ते. एतादृशानि लकाराणां नामानि निर्मितानि सन्ति. अतः लकाराणां नामानि रैंडमली कृतानि न सन्ति, पैटर्न अस्ति तत्र. लट लिट लुट लृट लेट लोट एते सर्वे टकारान्ताः लकाराः. लंग लिंग लुंग लृंग एते सर्वे ङकारान्ताः लकाराः. एतादृशं संस्कृतभाषायां दश लकाराः सन्ति. अनेन रूपेण अनया आवल्या वयं लेखितुं शक्नुमः ल अ ई उ रु ए ओ तथा ट ङ मैट्रिक्स कुर्मश्चेत् तत्र लट लिट एतेषां सर्वेषां लकाराणां नामानि स्थापयितुं शक्यन्ते. एतेषां सर्वेषां लकार इति किमर्थं नाम अस्ति? किमपि कारणं नास्ति. सर्वेषां प्रथमवर्णः ल अस्ति, अतः लकार. यथा वयं वदामः किल अकारः पकारः टकारः दकारः, तथैव सर्वेषां लकाराणां प्रथम अक्षरं प्रथमवर्णः ल अस्ति, अतः तेषां सर्वेषां लकार इति नाम दत्तमस्ति. एतावत्पर्यन्तं संशयास्सन्ति चेत् पृच्छन्तु, नो चेत् अग्रे गच्छामः. Notation, but I'm not getting how la is the first letter. No. How la is first letter? That is just Panini wanted some letter, so he introduced a letter called la. I'm not saying that la is the first letter. I'm saying that la plus a plus t is equal to lat. This is how the lakar and the names of the lakaras are created. Yeah, I understood the names how it has come. But what I wanted to know is why la? Why not some other letter? Is there a reason? Probably this was used much before the Vyakaran was written, so he just used the words that people were using before it. Okay. Remember, grammar comes later, the language comes first, right? So whatever is there, whatever is bhashayam yat prachalat asti, tasseva prayogam krutva vyakaranasya nirmitihi bhavati. So because people were using the names of these lakaras, he just continued using them. अन्यः प्रश्नः अस्ति चेत् वदन्तु, नो चेत् अग्रे गच्छामः. अस्तु तर्हि अग्रे गच्छामः. एतेषां सर्वेषां लकाराणां मूलरूपेण विभागद्वयं कृतम् अस्ति. अतः स्मरन्तु, सर्वेषां लकाराणां संख्या दशलकाराः, तेषां विभागद्वयं कृतम् अस्ति. कालवाचकाः लकाराः नो चेत् भाववाचकाः लकाराः. कालवाचकाः इत्युक्ते प्रायः वयं सर्वे सम्यक् रूपेण जानीमः. आङ्ग्लभाषायां टेन्स् इति वदामः, फ्यूचर् टेन्स्, पास्ट् टेन्स्, प्रेसेण्ट् टेन्स्, एते सर्वे टेन्सेस्, एते सर्वे कालवाचकाः लकाराः सन्ति. अतः स्मर्तव्यं, संस्कृतभाषायां लकाराणां प्रयोगः केवलं कालं दर्शयितुं न क्रियते, भावमपि दर्शयितुं क्रियते. अतः लकाराणां विभागद्वयं कृतं, कालवाचकाः लकाराः भाववाचकाः लकाराः. अतः कालवाचकाः लकाराः कालं निदर्शयन्ति. कालानां सामान्यरूपेण त्रयः भेदाः. वर्तमानकालः लट् लकारेण निर्दिश्यते. भूतकालार्थं त्रयलकाराः दत्ताः सन्ति, लिट् लकारः, लङ् लकारः, लुङ् लकारः. एतेषु प्रायः लङ् लकारः सर्वैः पठितः, अस्माकम् अभ्यासक्रमे अपि अस्ति, अवदत् अपठत् इति तस्य रूपाणि भवन्ति. परन्तु अन्यौ अपि द्वौ लकारौ, लिट् लकारः तथा लुङ् लकारः, संस्कृतभाषायां भूतकालार्थः प्रयुज्यते. यदि भिन्नानां कवीनां रचनाः पश्यामश्चेत्, नो चेत् पुराणानि पश्यामश्चेत्, देवीभागवतं पश्यामश्चेत्, महाभारतं रामायणं पश्यामश्चेत्, तत्र लिट् लकारस्य लुङ् लकारस्य प्रामुख्येन प्रयोगः कृतः दृश्यते. लङ् लकारः पूर्वस्मिन् काले तादृशः प्रचलितः नासीत् यादृशः अद्य अस्मिन् काले लङ् लकारस्य प्रयोगः भवति. पूर्वस्मिन् काले प्रायः लिट् लकारस्य लुङ् लकारस्य च प्रयोगः प्रामुख्येन आसीत्.
अतः भूतकालस्य त्रयः लकारः सन्ति लिट् लकारः लङ् लकारः लुङ् लकारः भविष्यकालार्थं लकारद्वयं कृतमस्ति लुट् लकारः लृट् लकारः एतादृशं षट् लकाराः कालं निदर्शयन्ति वर्तमानकालार्थम् एकः लकारः भूतकालार्थं त्रयलकारः भविष्यत्कालार्थं द्वौ लकारौ एतादृशं षट् लकाराः कालं निदर्शयन्ति भाववाचकाः लकाराः भावं निदर्शयन्ति भाव इत्युक्ते किम् आज्ञा भवेत् प्रार्थना भवेत् इच्छा भवेत् एतादृशां भावानां निदर्शनं लोटलकारेण तथा लिङ्गलकारेण क्रियते अतः आज्ञां दर्शयितुं प्रार्थनां दर्शयितुं लोट्लकारस्य प्रयोगं कर्तुं शक्नुमः लिङ्गलकारस्य अपि प्रयोगं कर्तुं शक्नुमः क्रियातिपत्ति नाम कश्चन भावः अस्ति अहं न जानामि अभवत् अभ्यासक्रमे अस्ति वा लृङ्लकार वा नास्ति परन्तु अनन्तरम् अग्रे गत्वा स्पष्टीकरिष्यामि क्रियातिपत्ति इति कश्चन भावः अस्ति तदर्थं लृङ्लकारस्य प्रयोगः भवति एतादृशं त्रयाणां लकाराणां प्रयोगः भावं दर्शयितुं क्रियते पुनरेकवारं वदामि षण्णां लकाराणां प्रयोगः कालं निदर्शयितुं क्रियते त्रयाणां लकाराणां प्रयोगः भावं दर्शयितुं क्रियते 6+3=9 एकः लकारः इतोपि अवशिष्टः अस्ति लेट् लकारः कालवाचकः अपि अस्ति भाववाचकः अपि अस्ति लेट् लकारस्य प्रयोगः कालं दर्शयितुम् अपि कृतः दृश्यते भावं दर्शयितुम् अपि कृतः दृश्यते अतः दशलकाराणां प्रामुख्येन विभागद्वयं कृतं कालं निदर्शयितुं षट् लकाराः भावं निदर्शयितुं त्रयलकाराः लेट् लकारः तु कालम् अपि निदर्शयति भावमपि निदर्शयति कुत्रापि प्रश्नः अस्ति चेत् वदन्तु नो चेत् अग्रे गच्छामः In the previous slide, we saw A, E, U, R, and A and O forming shatlakaras. So, does this swara has anything to do with finding out which vachaka it is or which tense it is, like A for vartamana? No, it is a random. It is just some sequence that has been derived, and it has nothing to do with the meaning or any other thing related to the lakara. It is just like, if I understand it right, it is just like there were some 10 random names and people came up with a pattern to remember these names very easily. So they just said, let's take L. See, that letters, the letters T and N, which are occurring at the end of the lakaras, they are extremely important. They have a significance. So if the lakar ends in a T, it has a different purpose. If a lakar ends in a N, it has a different purpose. So as far as grammar is concerned, T and N are very important. But the swaras present over there, whether it is a L or a Li or a Lu, that swara doesn't play any role in deciding what the functionality of the lakara is. Okay. Okay. Thanks. Okay? Yeah. Anya prashna asti chet vadantu? Astu tarhi agre gacchamaha. Idanim sarvaprathamam kalam ye lakarah nidarshayanti tesham adhyanam krutva. अनन्तरं भाववाचकलकाराणां विषये पश्यामः अतः कालं षट् लकारः निदर्शयन्ति तेषु प्रथमः अस्ति लट् लकारः वर्तमानकालं निदर्शयति वयं सर्वे सम्यक् रूपेण प्रायः वर्तमानकालं जानीमः तत्र किमपि नूतनं नास्ति प्रत्ययाः सन्ति परस्मैपदस्य ति तः अन्ति सि थः थ मी वहा महा उदाहरणं पठति पठतः पठन्ति पठसि पठथः पठथ पठामि पठावः पठामः आत्मनेपदस्य ते इते अन्ते से इथे द्वे ए वहे महे उदाहरणं लभते लभेते लभन्ते लभसे लभेथे लभध्वे लभे लभावहे लभामहे
अत्र प्रश्नाः सन्ति वा प्राय वर्तमान काला सर्वे ज्ञायते तथापि प्रश्नाः सन्ति चेत् वदन्तु अत्र आवहे आमहे इति भवितव्यं वा न न न एवहे महे एव भवितव्यम् आवहे आमहे न भवितव्यम् So this pratyayas, the one that I have written on the left hand side, are really useful. You should memorize them, and you should with these pratyayas, it is very easy to directly attach a dhatu and create forms. And regarding bhaginyaha prashnaha, tatra avahe amahe kimartham nasti. So the general rule is that when a pratyaya starts with a vakara or a makara. When a pratyaya, not praha, ting pratyaya starts with a vakara or a makara, yatra pratyasya prarambaha vakarena nochet makarana bhavati, tatra extra akaraha agachati. So there will be labha plus avahe, labhavahe. So that extra akara comes by a different rule and it comes only when the pratyaya begins with a vakara or a makara. So you can see even in the parasmai pada, you have pathami, pathavaha, pathamaha. Tatrapi extra akara agachati, parantu saha akara pratyasya vibhagaha nasti, saha anyena kashchana sutrena agachati. Spashtamasti? Astu, astu. Agre gachamaha, idanim bhavishyat kalasya vishaye pashyamaha. भविष्यत काल इत्युक्ते फ्यूचर टेंस यत् इदानीं न अभवत् अग्रे गत्वा भविष्यति तस्य नाम भविष्यत कालः लृट् लकारः तथा लुट् लकारः एतौ द्वौ लकारौ भविष्यत काल क्रियां दर्शयितुं प्रयुज्यते इदानीं पश्यन्तु लृट् लकार तथा लुट् लकारयोर् मध्ये कः भेदः So one point you should understand here is these are not two interchangeable lakars. So you are not free or it is not left to you to decide when to use lrut lakar and when to use lut lakar. Lrut lakar lut lakar yor madhye vishishtha bhedaha asti kutra lut lakarasya prayogaha karaniyaha kutra lrut lakarasya prayogaha karaniyaha iti spashta rupena nishchitam asti. भवता मनसि आगच्छति चेत् लुट् लकारस्य प्रयोगं करोतु नो चेत् लृट् लकारस्य करोतु एतादृशं नास्ति अतः लृट् लकार लुट् लकारयोः कः भेदः पश्यामः लृट् लकारः सामान्य भविष्यत्कालं निदर्शयति लुट् लकारः अनद्यतन भविष्यत्कालं निदर्शयति इदानीं स्पष्टीकरोमि संस्कृतभाषायां भविष्यत्कालस्य प्रकारद्वयमस्ति या क्रिया भविष्यत्काले भवति परंतु श्वः परश्वः नोचेत् अग्रिममासे भवति सा क्रिया अनद्यतन भविष्यत्काले भवति इति उच्यते अनद्यतन इत्युक्ते न अद्यतन तत् अनद्यतन एनीथिंग दैट डज नॉट हैपन टुडे बट इट हैपन्स टुमारो और आफ्टर विल बी कॉल्ड अनद्यतन So if it is a morning today and you are talking that today evening I am going to play cricket, then that is not an anadyatana bhavishyakal. Anadyatana ityukte shvaha aham kridam kridishami iti anadyatana kalaha. Tomorrow I will do something or next month or next week or next year. So anything that happens tomorrow or later is called anadyatana bhavishyakala. Anything that happens today is called adhyatana bhavishyakala. So lut lakar is particularly used for showing anadhyatana bhavishyakala. Ityukte yadi bhavan shvaha vanam gamishyati tarhi tatra gamadhatoho lut lakarasya prayogam krutva eva rupam karaniyam. Anadhyatana karyam darshayitum lut lakarasya prayogaha karaniyaha. Yatha रामः श्वः वनं गन्ता इदानीं गमधातोः लुट् लकारस्य रूपमस्ति गन्ता अतः वयं वदामः रामः श्वः वनं गन्ता रामः श्वः वनं गमिष्यति
इति व्याकरूप व्याकरण दृष्ट्या संपूर्णम अशुद्धम वाक्यम अस्ति. अकॉर्डिंग टू द रूल्स ऑफ ग्रामर यू कैनॉट से रामः श्वः वनं गमिष्यति. यू मस्ट से रामः श्वः वनं गन्ता बिकॉज इट इज अनद्यतन भविष्यत्काल एंड लुट लकार इज पर्टिक्युलरली स्पेसिफाइड फॉर अनद्यतन भविष्यत्काल. इफ इट इज नॉट श्वः, इफ इट इज अद्य रात्रौ, देन यू आर परफेक्टली फ्री टू से रामः अद्य रात्रौ वनं गमिष्यति. अतः स्मरन्तु संस्कृत भाषायां अनद्यतन भविष्यकालं निदर्शयितुं लुट् लकारस्य प्रयोगः भवति. सामान्य भविष्य, सामान्य इत्युक्ते किम्, आइदर इट इज नॉट अनद्यतन और यू डोंट नो. सो इफ यू जस्ट वांट टू से राम विल गो टू द जंगल, यू डोंट नो वेदर इट इज टुडे और वेदर, यू डोंट नो वेदर इट इज टुमारो और एनीथिंग. सो फॉर सच सिंपल केसेस ऑल्सो यू कैन यूज लुट् लकार. So as long as there is a direct reference to when the action is going to happen, and if that reference is tomorrow onwards, you must use lut lakar. Kimartham anadyatana bhavishyat kalam nidarshayatum lut lakarasya prayoga bhavati, anyatra sarvatra lut lakarasya prayogam kartum shakyate. So lut lakar is samanya, samanya ityukte default or common. If nothing else can be applicable, then you use lut lakar. But if lut lakar is applicable, you use lut lakar. Now, having said all this, I must make it clear that today in spoken Sanskrit, the use of lut lakar is almost extinct. Adya vayam sarvatra lut lakarasseva prayogam bhashayam kurmaha. So we say ramaha varam gamishyati, we say ramaha adya ratra varam gamishyati, वी से रामः श्वः वरं गमिष्यति. सर्वत्र वयं लुट् लकारस्यैव प्रयोगं कुर्मः. किमर्थं? भाषा सौकर्यार्थं, भाषा सौलभ्यार्थं. व्हाई डील विद लाइक टू लकारास, लेट्स जस्ट पिक अप वन लकार एंड स्टिक टू इट. एतादृशं भाषा सौलभ्यार्थं अस्माभिः लुट् लकारस्य प्रयोगः क्रियते. सो इट इज, सो आई एम नॉट गोइंग टू से दैट ऑल दीस यूसेजेस आर कंप्लीटली रॉन्ग. एवरीबडी यूजेस इट, सो यू कैन कंटिन्यू यूजिंग इट. But as far as rules of grammar are concerned, you cannot say Ramaha Shuha Vanam Gamishyati according to rules of grammar. But again, there is this statement called Prayoga Sharanaha Vayakaranaha. So it means that grammar cannot dictate the language dictates the grammar. So if everybody is using Ramaha Shuha Vanam Gamishyati today, and if the experts in this field are okay with using that, then you say that it is okay to use Lrut Lakar in all cases. But you should keep at the back of your mind that in such cases, actually what the grammar recommends is lut lakar only. Any questions so far? Kutrabhi prashna hodhe. Haan, vadatu. Sujata asmi. Haan, vadatu. लुट् लकारस्य प्रयोगं यत् कुत्रापि इतिहासेषु काव्येषु दृश्यते वा? सर्वत्र दृश्यते. कालिदासम् उद्घाटयतु, देवीभागवतं, महाभारतम् उद्घाट्य, सर्वत्र दृश्यते. केवलम् इदानीमेव लुट् लकारस्य प्रयोगः न भवति, साहित्ये बहुत्र लुट् लकारस्य प्रयोगः दृश्यते. अस्तु, आम्, धन्यवादः. अन्यः प्रश्नः अस्ति वा? सो दीस् लकार्स्, दिस् इस् अ फ्रोम् दिस् क्वेश्चन् ऐ एक्चुली रिमेम्बर्, दीस् लकार्स् आर् बै नो मीन्स् एक्स्टिङ्क्ट्. सो यू डोण्ट् थिङ्क् लुट् लकार् इस् एन् एक्स्टिङ्क्ट् लकार् देट् नो बडी यूसेस्. ऐडियली एव्रीबडी शुड् यूस् लुट् लकार् वेन् एवर् दे आर् टाकिङ्ग् अबौट् अनद्यतन भविष्यत्काल. साहित्ये अपि तथैव दृश्यते, परन्तु अद्य द स्टेट् आफ् लेङ्ग्वेज् अन्फार्चुनेट्ली इस् वेरि बेड्. And so when you are trying to pull people towards the language, if you try to add additional lakaras, it will only create complexity and people will run away from the language. So just for all practicality, people say we will use lrut lakar for everything. Ideally, Nilesh Mahadaya, ha vadatu. Eka anya prashna, natakeshu drushyate va? Etohi natakanam kavyeshu drushyate, natakeshu drushyate, sahityeshu drushyate, laliteshu drushyate, sarvatra drushyate. यतोहि नाटकानां प्रयोगं प्रयोजनं तु सर्वत्र जनरञ्जनाय, जनानां प्रयोगाय अपि भवति, सुखाय अपि भवति. तत् सम्यक् अस्ति, परन्तु नाटकानां प्रयोगः यत्र भवति तत्र प्रायः तत्र शब्दपरिवर्तनं कृत्वापि नाटकानां प्रयोगः भवितुं शक्यते.
तो यदि कोऽपि लुट् लकारं न जानाति किं कुर्मः तत्र लुट् लकारस्य स्थाने लुट् लकारस्य प्रयोगं कृत्वा समर्पयामः इति किमपि चिन्तयित्वा परिवर्तनं कर्तुं शक्यते मूलनाटकेषु तु सर्वदा तस्य प्रयोगं भवति सम्यक् महाभारतं पश्यतु रामायणं पश्यतु देवीभागवतं पश्यतु सर्वत्र दृश्यते परन्तु महाभारते एतत् सर्वं तु पुराणमस्ति कालिदासस्य कादम्बरीं पश्यतु सर्वत्र दृश्यते चिन्ता मास्तु प्रायेण प्रयोगसमये नाटकेषु सुलभ अवगमनाय प्रायः किञ्चित् परिवर्तनं क्रियते क्रियते सम्यक् सम्यक् धन्यवादः धन्यवादः अतः किमर्थम् अद्य प्रयोगः न भवति भाषासौलभ्यार्थमेव प्रयोगः न क्रियते परन्तु करणीयः अतः लृट् लकारस्य प्रत्ययाः उदाहरणानि तु सर्वे जानन्ति स्यति स्यतः स्यन्ति स्यथि स्यसि स्यथ स्यथ स्यामि स्यावः स्यामः दास्यति उदाहरणं दास्यति दास्यतः दास्यन्ति एतादृशः आत्मनेपदे अपि स्यते स्येते सन्ति स्यन्ते एतादृशानि रूपाणि भवन्ति लुट् लकारस्य उदाहरणानि दर्शयामः लुट् लकार पश्यामः लुट् लकारस्य कानिचन उदाहरणानि पश्यामः सो यु विल् गेट् यूस् टु हौ अ लुट् लकार लुक्स् लैक् रामः श्वः वनं गन्ता भवान् अग्रिममासे गीतां पठिता वा सामान्यभाषायाम् अग्रिममासे भवान् गीतां पठिष्यति वा परन्तु अग्रिममासे इति लिखितमस्ति अतः लुट् लकारस्य प्रयोगः करणीयः भवान् अग्रिममासे गीतां पठिता वा अहं परश्वः परीक्षां लेखितास्मि लेखिष्यामि इति न लेखितास्मि वयं मंगलवासरे मिलित्वा यज्ञं कर्ता स्मः त्वं अग्रिमवर्षे कुत्र क्रीडितासि यूयं श्वः परश्वः वा चलचित्रं द्रष्टास्थ द्रक्षथ इति न द्रष्टास्थ अतः अत्र सर्वत्र पश्यामश्चेत् गन्ता पठिता लेखिता कर्ता क्रीडिता सर्वत्र दृष्टामध्ये अपि श्रुत्वं भवति अथ टा आगच्छति मूलरूपेण ता अस्ति अतः सर्वेषु रूपेषु अत्र ता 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 इति दृश्यते लुट् लकारस्य सर्वेषु रूपेषु ता इति दृश्यते पठिता पठितारौ पठितारः पठितासि पठितास्तः पठितास्थ पठितास्मि पठितास्मः पठितास्मः एते नव रूप एतानि नवरूपाणि सन्ति अतः लुट् लकारस्य अन्यत् नाम ता भविष्यकालः इति अपि अस्ति अतः बहुषु स्थलेषु लुट् लकारः इति न वदन्ति ता भविष्यकालः इति अपि वदन्ति किमर्थं वदन्ति सर्वत्र सर्वेषु रूपेषु ता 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 इति आगच्छति अतः लुट् लकारं ता भविष्यत्काल लुट् लकारः ता भविष्यत्कालः इति नाम्ना अपि ज्ञायते अग्रे गच्छामः अस्तु तर्हि इदानीं भूतकालस्य विषये पश्यामः भूतकालस्य अपि लकारत्रयम् अस्ति त्रयः लकारः सन्ति लङ् लकारः लुङ् लकारः लिट् लकारः भविष्यत्कालवत् अत्रापि विशिष्टः भेदः अस्ति प्रत्येकस्य लकारस्य प्रयोजनमस्ति कस्मिंश्चिदपि स्थले कोऽपि अन्यः लकारः प्रयोक्तुं न शक्यते पश्यन्तु लङ् लकारः अनद्यतनभूतकालं निदर्शयति सो जस्ट् लैक् द वे यु हाव् अनद्यतन भविष्यत्काल यु केन् हाव् अनद्यतन भूतकाल यत् किमपि अद्य न अभवत् ह्यः नो चेत् परह्यः नो चेत् पूर्वस्मिन् मासे नो चेत् पूर्वस्मिन् वर्षे अभवत् तत्सर्वम् अनद्यतन न अद्यतन इति अनद्यतन अद्यतन इत्युक्ते टुडे न अद्यतन इत्युक्ते नाट् टुडे sometimes in the past last week last month something like that so lang lakaraha anadyatana bhutakalam nidarshayati lung lakaraha samanya bhutakalam nidarshayati just like the way bhavishyat kala atrapi bheda dvayam asti lang lakaraha anadyatana bhutakalam nidarshayati lung lakaraha samanya bhutakalam nidarshayati lit lakaraha परोक्षभूतकालं दर्शयति इदानीं वदामि परोक्षभूतकालम् इत्युक्ते किं परन्तु तस्मात् पूर्वं लङ्लकार लुङ्लकाराणां विषये लकारयोः विषये अधिकं जानीमः लङ्लकारः अनद्यतनभूतकालं निदर्शयति
अतः सः यः मन्दिरम् अगच्छत् इति सम्यक् अस्ति. यः इत्युक्ते अद्य नास्ति, यः अस्ति, अतः सः यः मन्दिरम् अगच्छत्. परन्तु सः अद्य प्रातः मन्दिरम् अगच्छत् इति व्याकरणरूपेण सम्यक् नास्ति. किमर्थं नास्ति? अद्यतनभूतकालः नास्ति, अनद्यतनभूतकालः नास्ति, तत्र अद्यतनभूतकालः अस्ति. अतः तत्र लग्लकारस्य प्रयोगः न करणीयः, अतः फाल् बैक् द डिफाल्ट् वन्, सामान्यभूतकालस्य प्रयोगः करणीयः. सः अद्य प्रातः मन्दिरम् अगमत्. गमधातोः लुङ्लकारस्य रूपमस्ति अगमत्, लङ्लकारस्य रूपमस्ति अगच्छत्, लुङ्लकारस्य रूपमस्ति अगमत्. अतः सः अद्य प्रातः मन्दिरम् अगमत् इति वदामः. इदानीं पश्यतु परोक्षभूतकालम् इत्युक्ते किम्. परोक्ष इत्युक्ते अक्ष्णः परः. यत्किमपि अस्माकं नेत्रयोः अग्रे न भवति, नेत्रयोः परः भवति, तत् परोक्षम्. एनीथिङ्ग् दट् यू डोण्ट् सी हेपनिङ्ग्, यू हेव् नाट् सीन् हेपनिङ्ग् बट् यू हेव् हर्ड् अबौट् इट्, टु इण्डिकेट् दट् इन् संस्कृत् you are supposed to use paroksha bhutakal. Udharanam kim? Ramaha vanam jagama. Ramaha vanam agachhat iti na vadamaha. Kimartham na vadamaha? Vayam drishtavantaha va ramaha vanam agachhat va na agachhat? Vayam na drishtavantaha. Vayam pustakeshu, grantheshu, ramayaneshu pathitavantaha. Ramaha vanam jagama. Atah vayam vadamaha ramaha vanam jagama. Atah smarantu भूतकालस्य प्रयो भेदाः त्रयभेदाः. अनद्यतनभूतकाल इस् बै लङ्लकार, सामान्यभूतकाल इस् बै लुङ्लकार, एण्ड् एनिथिङ्ग् दट् यू हेव् नाट् सीन् इट् मे नाट् बि फ्रोम् रामायण अण्ड् महाभारत, इट् केन् बि सम् यस्टर्डेज़् इवेण्ट् आल्सो. नरेन्द्र मोदी यः दिल्लीं जगाम, यू डिड् नाट् सी, ही वेण्ट् यस्टर्डे बट् यू डिड् नाट् सी. एनिथिङ्ग् दट् यू डिड् नाट् सी यू शुड् यूस् लिट् लकार फार् इण्डिकेटिङ्ग् इट्. अक्ष्णः परः इत्युक्ते परोक्षः. मेनी बुक्स् से दिस् दट् लिट् लकार इस् यूस्ड् फार् इण्डिकेटिङ्ग् थिङ्ग्स् इन् एक्स्ट्रीम् पास्ट्, दट् इस् अब्सल्यूट्लि इन्करेक्ट्. लिट् लकार केन् बि यूस्ड् फार् इण्डिकेटिङ्ग् थिङ्ग्स् दट् हेपन्ड् यस्टर्डे आल्सो. द रूल् इस् द थिङ्ग्स् शुड् नाट् बि विजिबल् सीन् बै यू, हर्ड् बै फ्रोम् सम्बडि एल्स् आर् गेदर्ड् फ्रोम् सम् अदर् सोर्स् बट् नाट् सीन् बै यू. एतादृशम् एतादृशीं क्रियां दर्शयितुं परोक्षभूतकालस्य प्रयोगः भवति. अतः सः यः मन्दिरम् अगच्छत् इति सम्यक्, सः अद्य प्रातः मन्दिरम् अगमत् इति सम्यक्, रामः वनं जगाम इति सम्यक् अस्ति. एतादृशम् एतेषां त्रयलकाराणां प्रयोगः करणीयः. अत्रापि स्मरन्तु, अद्य संस्कृतभाषायां लुङ्लकारस्य प्रयोगः न भवति, लिट् लकारस्य प्रयोगः न भवति, वयं सर्वत्र लङ्लकारस्यैव प्रयोगं कुर्मः, किमपि न कर्तुं शक्यते, कालाय तस्मै नमः इति उक्त्वा लङ्लकारस्य प्रयोगः सम्यक् अस्ति इति मनसि निधाय अग्रे गच्छन्तु. परन्तु स्मरन्तु, व्याकरणरूपेण लुङ्लकार लिट् लकारस्य प्रयोगः एव एतेषु स्थलेषु सम्यक् अस्ति. बहुषु नाटकेषु, ग्रन्थेषु, पुराणेषु लुङ्लकारस्य लिट् लकारस्य प्रयोगः बहु सरलरूप बहु प्रकारेण कृतः दृश्यते. भगवद्गीतायाम् अपि बहुषु स्थलेषु लुङ्लकारस्य लिट् लकारस्य प्रयोगः भवद्भिः द्रष्टुं शक्यते. संशयः अस्ति चेत् सन्ति चेत् वदन्तु, नो चेत् अग्रे गच्छामः. हा, गतवान् इति सर्वं तवतु प्रत्ययः अस्ति, लकारः नास्ति. तस्य विषये किं कस्मिंश्चित् अन्यस्मिन् वर्गे वदामः. सो देर् इस् अ लाट् टु टेल् अबौट् इट् बट् प्रोबब्लि दट्स् गोयिङ्ग् टु बि अ कम्प्लीट् डेवियेशन्. बट् गतवान्, गतवती, एतानि सर्वाणि क्रियापदानि न सन्ति, एतानि सर्वाणि नामपदानि सन्ति. गम प्लस् क्तवतु, गतवत्, तस्य प्रथम एकवचनं गतवान्, गतवन्तौ, गतवन्तः, एतादृशम् एतानि सर्वाणि नामानि सन्ति. अतः इफ् यु टेक् अ सेण्टेन्स् रामः वनं गतवान्, यु इण्टर्प्रीट् इट् इन् इङ्ग्लिश् एस् राम् वेण्ट् टु जङ्गल्,
परंतु मूलरूपेण पश्यामश्चेत् अस्मिन् वाक्ये क्रियापदमेव नास्ति। रामः अपि सुबन्तं, वनमपि सुबन्तं, गतवान् अपि सुबन्तं। तस्य कः अर्थः भवति, कीदृशा करणीया, तत्सर्वं किञ्चित् क्लिष्टमस्ति। लकाराणां विषये तत्र चर्चा अपि नास्ति, अतः अत्र न पश्यामः। Okay, but we can use it for Aradhyatana, Samanya and Paroksha, right? I mean, it doesn't matter. Yes, you can use, actually you cannot use rather, but yeah, I mean, today you can use, so you can continue using it. Okay, one last question. Yes. Narendra Modi went to Delhi. I didn't see that. Pratyaksha, by my own eyes, I didn't see, but it was captured in a camera and I saw that in my... through my eyes. I mean, I didn't see directly. As long as you see it through your eyes, you cannot use paroksha. Akshanaha paraha. Ittute yat akshanaha samipe na bhavat tat. Okay, even if it's like it's shown in TV. Yeah, yeah, whatever. Yeah. Okay. Correct. So as long as you kahi suni baat, iti Hindi bhashayam vadamaschet, paroksha bhutakalase prayoga bhavati. Otherwise, see, what you'll say, I saw the Ramayana serial on TV, now I cannot use a paroksha bhutkal. Now, these logics don't make any sense. Okay. You get what I'm saying, right? Yeah. Right. Okay. Any questions? Kripya mute karo tu. Agre gachhamah tarhi. Lang lakarasya vishaye pashyamah, sarve prayah jananti. Ta tam an sa tam ta am vam. तत्र प्रत्यये सकारः अस्ति परन्तु रूपे विसर्गः आगच्छति। अपठत, अपठताम, अपठन, अपठः, अपठतम, अपठत, अपठम, अपठाव, अपठाम। आत्मनेपदस्य प्रत्ययाः त इताम अन्त, थाः इथाम ध्वम, इ वहि मही, अलभत, अलभेताम, अलभन्त, अलभथाः, अलभेथाम, अलभध्वम, अलभे, अलभावहि, अलभामहि। So this is the tense that you typically use in your sentences. प्रायः सर्वे अस्य विषये पुस्तके अभ्यासक्रमे अपि पठितवन्तः। अतः अग्रे गच्छामः, लुङ् लकार लिट् लकारस्य उदाहरणानि पश्यामः। पुनरेकवारं स्मरन्तु, लुङ् लकार इत्युक्ते सामान्यभूत, लिट् लकार इत्युक्ते परोक्षभूत। प्रथमं लुङ् लकारस्य उदाहरणानि पश्यामः। सः वनम् अगमत्, अगच्छत् इति वयं सामान्यरूपेण वदामः, सः वनम् अगमत्। भवान् किम् अकार्षीत्, भवान् किम् अकरोत् इति अर्थः। छात्रः पाठम् अपाठीत्, छात्रः पाठम् अपठत् इति अर्थः। प्रातः सूर्योदयः अभूत्, अभवत् इति लङ्लकारे भवति, अभूत् इति लङ्लकारे भवति। सा उत्तरम् अवादीत्, अवादत् इति सामान्यरूपेण अवादीत् इति लङ्लकारे। किं कविः काव्यम् अलेखीत्, किं कविः काव्यम् अलिखत् इति प्रश्नः लुङ्लकारे। किं कविः काव्यम् अलेखीत्, सो अद्राक्षीत्, अकार्षीत्, अपाठीत्, एतानि सर्वाणि रूपाणि बहुषु स्थलेषु साहित्ये अपि दृश्यन्ते, पुराणेषु, वेदेषु, नाटकेषु, काव्येषु अपि दृश्यन्ते। लिट् लकारस्य उदाहरणानि पश्यामः। सः वनं जगाम, भवान् किं चकार, छात्रः पाठं पपाठ। सेम सेंटेंस विच इज ऑन द लेफ्ट हैंड साइड इन लुंग लकार, आई एम रिपीटिंग इट इन द लंग लकार, लिट लकार। प्रातः सूर्योदयः बभूव, सा उत्तरम् उवाद, किं कविः काव्यम् लिलेख। एतादृशाणि सर्वाणि लुंग लकार लिट लकारयोः उदाहरणानि सन्ति। अतः कालवाचकलकाराणां विषये संक्षेपरूपेण किं वक्तुं शक्नुमः, वर्तमानकालस्य एकः लट्लकारः, भूतकालस्य त्रयः अनद्यतनलङ्लकारः, सामान्यः लुङ्लकारः, परोक्षः लिट्लकारः, भविष्यत्कालस्य द्वयं
अनद्यतन लुट्लकारः सामान्यः लृट्लकारः प्रश्नः सन्ति चेत् वदन्तु अस्तु तर्हि अग्रे गच्छामः इदानीं कालवाचकलकाराणाम् अध्ययनम् अस्माभिः पूर्णरूपेण कृतम् अतः भाववाचकलकाराणां विषये पश्यामः तत्र प्रथमः अस्ति लोटलकारः इदानीम् अहं न जानामि अभ्यासक्रमे किं पाठितम् अस्ति परन्तु प्रायः संस्कृत अभ्यासक्रमेषु पुस्तकेषु एतत् पाठ्यते यद् लोट्लकार इत्युक्ते आज्ञा कुत्रापि आज्ञा कुर्मश्चेत् लोट्लकारस्य प्रयोगं करोतु इति पाठ्यते तत् सम्यक् अस्ति परन्तु लोट्लकारस्य प्रयोगः केवलम् आज्ञां कर्तुं न भवति बहुषु अर्थेषु भवति अतः सर्वेषाम् अर्थानाम् अत्र ज्ञानं प्राप्नुमः सर्वप्रथमं तु आज्ञा शिक्षकः छात्रम् आज्ञापयति एतत् पुस्तकं पठ स्ट्रेट् आर्डर् आज्ञा अस्ति अतः लोट्लकारस्य प्रयोगः कृतः प्रश्नः छात्रः पृच्छति किम् अहं व्याकरणं पठामि सो इट् इस् अ क्वश्चन् आस्क्ड् बै समबडी शुड् ऐ डू समथिङ्ग् किम् अहं व्याकरणं पठामि तत्रापि लोट्लकारस्य प्रयोगः भवति प्रार्थनां कर्तुम् अपि लोट्लकारस्य प्रयोगः भवति पिता आचार्यं वदति मम पुत्रं पाठयतु भवान् सो इट् इस् नाट् एन् आर्डर् पिता केनाट् गिव् एन् आर्डर् टु अ टीचर् रिक्वेस्ट् प्रार्थना अस्ति मम पुत्रं पाठयतु भवान् कृपया पाठयतु इति अर्थः आमन्त्रणं रामः वदति श्वः भवान् मम गृहम् आगच्छतु सो इट् इस् नाट् अ रिक्वेस्ट् इट् इस् नाट् एन् आर्डर् इट् इस् नाट् अ क्वश्चन् आमन्त्रणमस्ति मम गृहम् आगच्छतु इति आमन्त्रणमस्ति अतः तदर्थमपि लोटलकारस्य प्रयोगः भवति पद्धतिः प्रोसेस् और् मेथड् देहलीनगरम् अनेन मार्गेण गच्छतु अत्र आज्ञा अपि नास्ति प्रश्नः अपि नास्ति प्रार्थना अपि नास्ति आमन्त्रणमपि नास्ति इट्स् अ सिम्पल् प्रोसेस् हौ डु यु डू समथिङ्ग् देहलीनगरम् अनेन मार्गेण गच्छतु अनन्तरम् आशीर्वादः विजयी भव यशस्वी भव एषा आशीर्वादः अस्ति अतः आज्ञा प्रश्नः प्रार्थना आमन्त्रणं पद्धतिः आशीर्वादः एतेषु सर्वेषु अर्थेषु लोट्लकारस्य प्रयोगः भवितुम् अर्हति प्रश्नाः सन्ति तर्हि अग्रे गच्छामः लोट्लकारस्य प्रत्ययान् उदाहरणानि च पश्यामः तू ताम् अन्तु शून्यतं त आनि आव आम पठतु पठतां पठन्तु पठ पठतं पठत पठानि पठाव पठाम अत्र पश्यतु दिस् इस् द ओन्ली प्लेस् वेर् आ इस् देर् इन् द प्रत्यय सो निवेदिता भगिनी पूर्वं पृष्टवती तत्र आ आगच्छति वा लोट् लकारे केवलम् आगच्छति आनि आव आम इट् इस् अ पार्ट् आफ् द प्रत्यय ताम् इताम् अन्ताम् स्व इथां ध्वम् ऐ आवहै आमहै लभतां लभेतां लभन्ताम् लभस्व लभेथां लभध्वम् लभै लभावहै लभामहै प्रश्नः सन्ति अग्रे गच्छामः इदानीं लिङ्लकारस्य विषये पश्यामः इण्ट्रेस्टिङ्ग्लि लिङ्लकारस्य प्रकारद्वयमस्ति विधिलिङ्लकारः इति वयं सर्वे प्रायः जानीमः परन्तु तत्र आशीर्लिङ्ग् नाम अपि कश्चन लकारः अस्ति अतः पश्यामः विधिलिङ्लकारः इत्युक्ते किम् आशीर्लिङ्लकारः इत्युक्ते किम् सर्वप्रथमं विधिलिङ्लकारस्य विषये पश्यामः विधिलिङ्लकार can be used in every situation where a lot lakar can be used. So a lot lakar and a vidhiling lakar are completely interchangeable. Just like the way an object can have synonyms, in the same way vidhiling lakar and lot lakar are 99.9% identical and you can use either of them according to your choice in all these situations. Ajna, prashna, prarthana, आमन्त्रणं पद्धति आशीर्वाद सर्वत्र वयं द्रष्टुं शक्नुमः शिक्षकः छात्रम् आज्ञापयति अत्र आगच्छतु नो चेत् अत्र आगच्छेत्
भवान अत्र आगच्छतु, भवान अत्र आगच्छेत्, आज्ञारूपेण अपि प्रयोक्तुं शक्यते, किमहं खादानि, किमहं खादेयम्, प्रश्नरूपेण अपि भवितुं शक्यते, मम पुत्रं पाठयतु भवान, मम पुत्रं पाठयेत् भवान, कृपया मम गृहम् आगच्छतु, कृपया मम गृहम् आगच्छेत्, देहलीनगरम् अनेन मार्गेण गच्छतु, देहलीनगरम् अनेन मार्गेण गच्छेत्, आशीर्वादः विजयी भव, नो चेत् विजयी भवेः, सर्वत्र विधिलिङ्गलकारस्य अपि प्रयोगः भवितुं शक्यते. विधिलिङ्गलकार एंड लोट लकार आर ऑलमोस्ट इंटरचेंजेबल. एनी क्वेश्चंस सो फार? अस्तु, अग्रे गच्छामः. इदानीम् आशीर्लिङ्गलकारस्य प्रयोगम् अर्थं पश्यामः. सो आशीर्लिङ्गलकार हैज अ वेरी वेरी फाइन मीनिंग असोसिएटेड विद इट. सर्वप्रथमं आशिः इत्युक्ते ब्लेसिंग इति न. पश्यतु, ब्लेसिंग इत्युक्ते आशीर्वादः. तदर्थं तु विधिलिङ्गलकारस्य अथवा लोट लकारस्य प्रयोगः भवति. आशीर्लिङ्गलकारस्य प्रयोगः अप्राप्यस्य इच्छा. यू वांट समथिंग बट यू कैनॉट हैव इट इजिली. अप्राप्यस्य इच्छां प्रदर्शयितुं आशीर्लिङ्गलकारस्य प्रयोगः भवति. इच्छा तु अस्ति, परंतु इदानीं तत् अप्राप्यम् अस्ति. यू कैनॉट इजिली, यू कैनॉट ऑब्टेन इट, बट यू वांट इट. टू डिस्क्राइब दैट काइंड ऑफ भाव यू यूज आशीर्लिङ्गलकारः. आशी, the word आशी is derived from the word आशा. आशा means hope. I don't have enough capability, but I have a hope to do something or the other. To express this kind of meaning, you use आशीर्लिङ्गलकार. आशीर्लिङ्गलकारस्य अर्थः अप्राप्यस्य इच्छा इति अस्ति. उदाहरणानि पश्यामश्चेत् स्पष्टं भवेत्. अहं राष्ट्रपतिः भूयासम्. I have a strong desire to become राष्ट्रपति, but today it is not possible. अप्राप्यस्य इच्छा. अहं राष्ट्रपतिः भूयासम्. मम शत्रुः म्रियात्. अद्य मम समीपे तादृशी शक्ति नास्ति यत् अहं शत्रोः समीपे गत्वा तं मारयिष्यामि, परन्तु मम शत्रुः म्रियात् इति मम इच्छा अस्ति. विष्णुः मह्यम् आशीषः देयात्. I want the blessings from Lord Vishnu. सा मया सह विवाहं क्रियात्. अप्सरां पश्यामि चेत् किं चिन्तयामि? सा मया सह विवाहं क्रियात्. अप्राप्यस्य इच्छा. अहं भगवद्गीतां स्मर्यासम्. वन् डे ओर् द अदर् ऐ वाण्ट् टु मेमरैज़् एण्टैर् भगवद्गीता. टुडे इट्स् नाट् पासिबल् फार् मी. अहं भगवद्गीतां स्मर्यासम्. सो आल् इन् आल् दीस् सिचुवेशन्स् अप्राप्यस्य इच्छां दर्शयितुम् आशीर्लिङ्गलकारस्य प्रयोगः भवति. अतः लिङ्गलकारस्य प्रयकारद्वयमस्ति. विधिलिङ्गलकारः यः अस्माभिः सामान्यरूपेण पुस्तकेषु पठ्यते, तस्य प्रयोगः आज्ञा, प्रश्नः, प्रार्थना, आमन्त्रणं, पद्धति, आशीर्वादः एतेषु स्थलेषु भवति. अप्राप्यस्य इच्छां दर्शयितुं तु आशीर्लिङ्गलकारस्य प्रयोगः भवति. So आशीर्लिङ्गलकार is used at a lot of places in Vedas. You don't see that much usages after in the literature, but I'm not saying there is zero usage, but today it's almost nobody uses this लिङ्गलकार, आशीर्लिङ्गलकार in today in spoken Sanskrit. Any questions so far? Is it not impossible or not obtained yet? अप्राप्य इदानीम् अप्राप्य. सो इट इज नॉट इम्पॉसिबल, इट इज वेरी डिफिकल्ट टू अचीव, एंड इट इज नॉट पॉसिबल टू अचीव गिवन द करंट सिचुएशन. यू गेट व्हाट आई एम सेइंग? अत्र नॉट पॉसिबल किमर्थम? नॉट पॉसिबल इति न, डिफिकल्ट, इवन डिफिकल्ट किमर्थम? न प्राप्तम, इदानीं न प्राप्तम इति एव पर्याप्तं खलु? किम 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 So for example, just now if I want to go out in a hotel and I want to eat something, it is not obtained right now, but it is very easily possible for me. So you don't use Ashirlingalakara to denote that. Anything that is extremely difficult to obtain or anything that is going to require non-trivial efforts to obtain, for that you use Ashirlingalakara. Astu. Astu?
So anything that is not obtainable, but it is very easily obtainable, you just cannot use Ashirling Lakar for that. So the understand the word Ashi is derived from Asha, hope. You have hope of doing it one day or the other, is the underlying meaning. Astu? Anyaha prashna asti chet pruchhatu. अतः विधिलिङ्गलकारस्य प्रत्ययानुधारणानि पश्यामः इत इताम् युः इहि इतम् इत इयम् इव इम पठेत् पठेताम् पठेयुः पठेः पठेतम् पठेत पठेयम् पठेव पठेम आत्मनेपदे ईत ईयाताम् ईरन् ईथाः ईयाथाम् ईध्वम् ईय ईवहि ईमहि लभेत लभेयाताम् लभेरन् लभेथाः लभेयाथाम् लभेत्वम् लभेय लभेवहि लभेमहि. सो इन विधिलिङ्ग लकार एवरीवेयर यू सी एन ए ए ए पठेत् पठेताम् सर्वत्र आत्मनेपदे अपि परस्मैपदे अपि एतादृशं विधिलिङ्ग लकारस्य रूपाणि सन्ति. अग्रे लृङ् लकारस्य विषये पश्यामः. अन्तिमः लकारः लृङ् अन पेनल्टिमेट् लृङ् लकारः तस्य अर्थः अस्ति क्रियातिपत्ति. क्रियातिपत्ति इत्युक्ते किम्? आङ्ग्लभाषायां वयं किं वदामः? इफ् दिस् वुड् हेव् हेपन्ड् देन् देट् वुड् हेव् हेपन्ड्. सो टु इण्डिकेट् दिस् कैण्ड् आफ् सिनारियो इफ् दिस् वुड् हेव् हेपन्ड् देन् देट् वुड् हेव् हेपन्ड् वयं लृङ्लकारस्य प्रयोगं कुर्मः. उदाहरणं पश्यामश्चेत् स्पष्टं भवेत्. यदि वर्षा अभविष्यत् तर्हि सस्यानि अवर्धिष्यन्त. अन्फार्चुनेट्लि देर् इस् नो रेन्, but if it would had rained, the crops would have flourished. Yadi varsha abhavishyat tarhi sasyani avardishyanta. Yadi krishnaha gita na avadishyat tarhi arjunaha na ayotsyata. If krishna would not have had told the gita, arjuna would not have had fought the battle. Something, if something then something, for indicating that kind of scenario, if something would have or would not have happened, then something would have or would not have happened. To indicate this kind of scenario, lrung lakarasya prayogha bhavati. Yadi kai kai varab na aprakshit, tarhi ramaha vanam na agamishat. Aham adhyayanam akarisham chet, pariksham api alekhisham. If I would had studied, I would have written the exam. I did not study, so I did not write the exam. And underline meaning is, if I would had studied, I would had written the exam. Abhimanyuh chakravyuvam samyak adnyasyat chet saha kauravebhyah na parajeshat. Jnatavantaha? Prashnani santichet vadan. Haan, vadatu. That is, when yadi tarhi is being used, only this lrung lakar has to be used or any other... No. It's not about yadi tarhi. It's about something that would have happened or would not have happened. So yadi saha agamishyati tarhi aham gachami is also okay. Okay. It's okay. Basically, you see the examples, you'll understand the underlying. If it would have happened, then if he would have had come, then I would have had gone. If you want to express this meaning, then you should use lung lakar. But you can easily say, if he's coming, I am going. If you can say something like, if you want to say something like this, you can use lat lakar also. Mostly while using this lung lakar, yadi tarhi or chet will come. Haan, samyak. Yadi tarhi agachati, no chet chet agachati. Samyak. Agre gachamaha? Haan. It's more doubt. This is in, it seems like most of the things are in past tense here, is it? They are not in past tense, they can also be in the future tense. So, the meaning of, for example, aham adhyanam akarishyam chet pariksham api alekhisham, asya esha artha api bhavishyati, if I will study, then I will write the exam. Okay? So, asya artha aham adhyanam karishyami chet pariksham api lekhishyami, esha api bhavitum shakyate. So, it is not only past tense, it is used typically in past tense, but the grammar does not force that requirement. You can use in the future tense also. It should be used with an if-else condition. That is the primary requirement.
अन्यः प्रश्नः अस्ति चेत् वदतु नो चेत् अग्रे गच्छामः तर्हि अग्रे गच्छामः अन्तिमः स्पेशल् लकारः लेट् लकारः अहम् उक्तवान् लेट् लकारः काल लकारवाचकः अपि अस्ति भाववाचकः अपि अस्ति परन्तु लेट् लकारस्य अन्यः बहु महत्वपूर्णः विशेषः अस्ति लेट् लकारः केवलं वेदेषु प्रयुज्यते लौकिकसंस्कृते अस्य लकारस्य प्रयोगः न भवति सो अनलाइक द अदर लकारास यू कैनॉट यूज अ लेट लकार इन एनी ऑफ योर सेंटेंसेस यू आर नॉट अलाउड टू डू दैट बिकॉज लेट लकार इज स्पेसिफिकली मेंट फॉर वेदास एंड वेद हैव ऑलरेडी बीन रिटन सो वॉट एवर फॉर्म्स हैव बीन यूज्ड इन द वेदास आर द ओनली एग्जाम्पल्स ऑफ लेट लकार यू कैनॉट इवन कुक अप योर ओन एग्जाम्पल्स ऑफ लेट लकार Because while doing that, you will be using the late lakar in your own sentence, which is not allowed. Laukika samskrute late lakarasya prayogaha kadapi na karaniyaha na bhavati late lakarasya prayogaha kevalam vedeshu drushyate. Ataha vayam vadamaha late lakaraha kevalam vedeshu prayujyate. Vedeshu katham prayujyate? Vedeshu ayam lakaraha bhinneshu artheshu prayujyate. Sometimes it is used as a kala, sometimes it is used as a bhava. That is the reason you say it is a kalavachak lakara as well as a bhavavachak lakara. Vedeshu ayam lakaraha, vartaman kalaha, adnya, vidhi, eteshu, bhinneshu, artheshu, prayujyate. Udharanani pashyamaha, neta, indro, neshatu. Neta is leader, indra is indra, neshat is to sprinkle. Now, neshat is a form of late lakara because it cannot be derived from any other previous nine lakaras. Neshata means to sprinkle water. Neta Indro Neshatu. Iti late lakarasya rupam asti. If you want to use this sentence in your own language, you should use some other lakara. For example, you can say Neta Indro Neshati. You can use lat lakara there. Or you can say Aneshat, lang lakara. You cannot say Neshat. You cannot use a let lakar in your sentence. So the examples that I'm giving here, yani udharanani aham atra yachchan asmi, tani sarvani udharanani vedebhyah eva svikrutani santi. Vidyut patati, vidyut ityukte electricity, the lightning, patati ityukte patati. Idanim let lakare vayam kim vadamaha, vidyut patati. Parantu let lakare kim uchyate, vidyut patati. Prajapati udadhim chavayati. Chavayati means to force to move. Prajapati udadhim chavayati. Samanya samskrute vayam vadamaha prajapati udadhim chavayati. Parantu atra vadamashet prajapati udadhim chavayati. So late lakar is, for understanding the meaning of the late lakar, you should deal with read Vedas, and whatever the words are there, you should probably ask an expert of Vedas what is the meaning of them. You cannot just directly derive it from any other formula, just like we can do for other nine lakaras. Any questions on this? Yeah, one small doubt here. Haan, vadatu, vadatu. This is only including the Smriti. I honestly don't know details about it. Okay, thanks. So, to be very honest with you, these examples I have learned as a part of my grammar course. I took it from Ashtadhyayi, from the grammar books. So, if you particularly ask me, Neta Indro Neshat, Kutra Asti, Rudgvede Asti, Yajurvede Asti, Kutra Asti, Aham Praya Na Janami. Anyaha Prashna Asti Chet Vadantu. Ataha Sankshepena Pathathatoho Rupani Pashyamaha, Lat Lakarasya Bhavati Pathati. लिट् लकारस्य भवति पपाठ लुट् लकारस्य भवति पठिता लृट् लकारस्य भवति पठिष्यति लोट् लकारस्य भवति पठतु लङ् लकारस्य भवति अपठत् विधिलिङ्ग् लकारस्य भवति पठेत् आशीर्लिङ्ग् लकारस्य भवति पठ्यात् लुङ् लकारस्य भवति अपाठीत् लृङ् लकारस्य भवति अपठिष्यत् एतेषु लट् लकारः लुट् लकारः लोट् लकारः लङ् लकारः विधिलिङ्ग् लकारः आणि प्रायः लृङ् लकारः एते षट् लकारः नो चेत् पञ्च लकारः विधिलिङ्ग् लकारं यावत् अभ्यासक्रमे सन्ति
अन्येषां लकाराणां केवलं ज्ञानार्थम् अध्ययनं करणीयं। कुत्रापि भगवद्गीतां पठामः, साहित्यं पठामः चेत् तत्र लुट् लकारस्य नो चेत् लुङ् लकारस्य रूपम् आगच्छति चेत् तत्र सन्देहः मा भूत्। अतः एतेषाम् अन्येषां लकाराणाम् अध्ययनम् अपि करणीयम्। एते दशलकाराः एकया कारिकया स्मरणे स्थापयितुं शक्नुमः। लट् वर्तमाने लेट् वेदे, भूते लुङ् लङ् लिटस्तथा, विद्याशीशोस्तु लिङ् लोटौ, लुट् लृट् लृञ्च भविष्यति। पश्यतु, लट् वर्तमाने लेट् वेदे, भूतकाले लुट् लुङ् लङ् लिटस्तथा, विद्याशीशः विधिलिङ्लकारः आशीषः तु लिङ् लोटौ, लृट् लुट् लृट् लृञ्च त्रयः लकारः भविष्यत्काले, अतः भविष्यति। अतः लट् वर्तमाने लेट् वेदे, भूते लुङ् लङ् लिटस्तथा, विद्याशीशोस्तु लिङ् लोटौ, लुट् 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 लृञ्च भविष्यति। अनेन प्रकारेण दशलकाराणां स्मरणं कर्तुं शक्यते। प्रश्नाः सन्ति वा? अतः अग्रे गत्वा न सन्ति चेत् अभ्यासं पश्यामः। अत्रापि मया गीताश्लोकाः दत्ताः। हा, प्रश्नः अस्ति वा? एकः प्रश्नः। हा, वदतु। No, absolutely no. Late is only for Vedas. If there is, I'm not saying all these nine lakaras like 100% proof. But if there is something that does not fit in these lakaras, you should probably try to stretch one of them a little and try to see in which of them it fits. You are not allowed to use late lakaras for any reason. Understood, but late lakara follows a particular pattern. No, it does not. No, it doesn't. So, if you want to form a pattern, there are very complex patterns. But like for lat lakara, the pattern is very simple. Titaha anti sithata mi vahamaha. If you look at the pattern of lat lakara, you will think that just because they want to fit lat lakara in a pattern, an artificial pattern has been constructed. Exactly the question. Okay. Right. So there is no pattern which the rules follow. A pattern has been created so that the rules will fit. The forms will fit in there. Okay. Any other question? Late lakaraha vede bhavati, but is the converse also true? Vedas contain only late lakara and no other. Vedas contain all lakaras, including the late lakaras. Sarve lakaraha vedeshu prayujyante. Okay. Anya prashna? अस्तु, तर्हि अभ्यासं पश्यामः। निम्नलिखितेषु गीताश्लोकेषु स्थितानां क्रियापदानां लकारं निदर्शयत्। सो जस्ट् लैक् यस्टर्डे वी आस्क्ड् फार् गणास्, अत्र प्रथमद्वितीय अध्यायोः केचन श्लोकाः सन्ति, तेषां एतेषु श्लोकेषु कः किं क्रियापदमस्ति तत् दृष्ट्वा तस्य कः लकारः तत् निदर्शयत्। आचार्यम् उपसङ्गम्य राजा वचनम् अब्रवीत्, अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम, सिंहनादं विनोद्योच्चै शङ्खं दध्मौ प्रतापवान्, नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्, यावदेतान् निरीक्षेऽहं योद्धुकामान् अवस्थितान्, उवाच पार्थ पश्यैतान् समन्वेतान् कुरूनिति। अत्र द्वौ क्रियापदौ स्तः, द्वे क्रियापदे स्तः, उवाच तथा पश्य। धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत्, क्लैव्यं मास्मगमः पार्थ नैतत्त्वयुपपद्यते, इषुभिप्रतियोत्स्यामि पूजार्हावरिसूदन, भुञ्जीय भोगान् रुधिरप्रदिग्धान्, न योत्स्ये इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तत्र योत्स्ये इति क्रियापदमस्ति, सन्धिनियमम् अनुसृत्य एकारस्य लोपं कृत्वा न योत्स्य इति गोविन्दम् इति लिखितमस्ति, परन्तु मूलक्रियापदं तु योत्स्ये अपि एतदस्ति। तथैव अष्टमप्रश्ने क्लैव्यं मास्म गमः, तत्र मूलक्रियापदम् अगमः इति अस्ति, अगमत् अगमता अगमः इति अस्ति, तस्य अकारस्य केनचित् सूत्रेण लोपं कृत्वा गमः
इति अवशिष्यते। अतः एतादृश एतेषां सर्वेषां क्रियापदानां कः लकारः अस्ति तत् चिन्तयतु। गीता धातु गीतायाः धातूनां पुस्तकमस्ति चेत् तत्र दृष्ट्वा अपि अभ्यासं करोतु, चिन्ता मास्ति। प्रश्नाः सन्ति चेत् पृच्छन्तु, नो चेत् अद्य समापयामः। इट्स् आल्रेडि मोर् देन् वन् अवर् सो विल् स्टाप्। थेङ्क् यू वेरि मच् फार् अटेण्डिङ्ग् फार् टु डेस्। महोदय हा वदतु। चतुर्थे प्रश्ने दर्शयतु चतुर्थं प्रतिदिनं चैव तुमुलोभि अनुनादयन् तत्र क्रियापदं नास्ति एतद् अस्तु चिन्ता मास्तु, तत् क्रियापदं नास्ति इति अपि ज्ञातव्यं किल। व्यनुनादयन् इति क्रियापदं दृश्यते परन्तु क्रियापदं नास्ति तत् ज्ञातव्यम्, अत एव मया सः प्रश्नः दत्तः अस्ति। अस्तु अस्तु, अन्यः कोऽपि संशयः अस्ति चेत् वदतु। नो चेत् हा वदतु लट् लकारस्य आत्मनेपदी रूपाणि प्रत्ययः दत्तवान् तत्र दर्शयतु, तन् दर्शयतु एकनिमिषं। लकारस्य आत्मनेपदी प्रत्ययः लट् लकारः वा आत्मनेपदी अत्र उत्तमपुरुषस्य एकवचनं दर्शितमस्ति वस्तुतः तत् इ अस्ति न न नास्ति ए अस्ति ते ते अन्ते से इति द्वे एव हेमहे एव हेमहे इट्स् नाट् इ इ कम्स् इन् द भूतकाल पश्यतु अस्तु त इतामन्त थः इथां त्वम् इव हिमहि अत्र इकारः आगच्छति तत्र ए अस्ति एव हिमहि अस्तु तर्हि श्लोकान् पठामः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै पाणिनये नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सो थैंक्स एवरीवन, एंड इफ यू हैव एनी फर्दर क्वेश्चंस जस्ट फील फ्री टू राइट टू मी और यू कैन आस्क निवेदिता भगिनी एंड शी कैन शेड्यूल अनदर सेशन ऑन एनी पर्टिकुलर टॉपिक दैट यू वांट टू नो। धन्यवाद।